शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीदुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीरुहस्य बीजाय चूडामणिकृतविधुर्बलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीं निषेधस्थले कथम् इति विचार्यते। ननु कुत्र नकलञ्जं भक्षयेत् खलु। ननु नकलञ्जं भक्षयेदित्यत्र विध्यर्थे कथं नयर्थान्वयः इष्टसाधनत्वाभावस्य कृतिसाध्यत्वाभावस्य च बोधयितुम् अशक्यत्वादिति चेत् तत्र एतावत्पर्यन्तं किमागतम् इष्टसाधनत्वं कृतिसाध्यत्वं बलवदनिष्ठ अनुबन्धित्वम् इति त्रयमपि विध्यर्थः इत्यागतम्। विधिस्थले भवतु निषेधस्थले चेत् नै आगच्छति तर्हि कलञ्जभक्षणं तत्र निषिध्यते। तर्हि कलञ्जमिति पलाण्डु आनियन् अथवा लसून् इत्यादिकम् उच्यते खलु तत् भवति। लशुनं न पलाण्डु न प्रायः रेड् आनियन् किमपि तदुच्यते। तर्हि तत्र कलञ्जकर्मकमिदं यद् भक्षणमस्ति तत् तर्हि तत्र किं वक्तव्यं विध्यर्थ अभावः तत्र भवति इति वक्तव्यं। यत्र विधीयते यागादौ यथा विधिः भवति तद्वत् तदभावः निषिद्धस्थले भवेत्। तर्हि भक्षणे किं तत्र अन्वेतव्यं बलवदनिष्ठ अनुबन्धित्वाभावः इष्टसाधनत्वाभावः कृतिसाध्यत्वाभावश्च इति वक्तव्यं। किन्तु पलाण्डु भक्षणं यदस्ति तद् भुज्यते चेत् तत्र तृप्तिर्भवति। अतः तृप्तिरूप इष्टसाधनमस्ति अथवा इच्छादिवशात् बहूनां तत्र पलाण्डुभक्षणेन तत्र सम्यक् रुचिर्भवति इत्यतः इच्छा वा भवति। अतः तत्र इष्टसाधनत्वम् अस्ति। कृतिसाध्यं पलाण्डुभक्षणं शक्यते कर्तुं तु शक्यते भक्षणं तस्य अशक्यत्वं किमपि नास्ति। तर्हि तत्र इष्टसाधनत्वाभावः एवं कृतिसाध्यत्वाभावश्च नैव अन्वेतुं शक्नोति इत्यतः कथं निषेधस्थले उपपाद्यते इति आशङ्का। ननु नकलञ्जं भक्षयेदित्यत्र विध्यर्थे कथं नयर्थान्वयः इष्टसाधनत्वा अभावस्य कृतिसाध्यत्वा अभावस्य च बोधयितुम् अशक्यत्वात् तदभावः बोधयितुं नैव शक्यते इति चेन्न तत्र बाधात् इष्टसाधनत्वं कृतिसाध्यत्वं च न विध्यर्थः किन्तु बलवदनिष्ठाननुबन्धित्वमात्रं तदभावश्च मया बोध्यते। तर्हि निषेधस्थले एतादृशकर्मसु कृतिसाध्यत्वाभावः इष्टसाधनत्वाभावश्च यत्र न सम्भवति तादृशस्थलेषु निषेधस्थले किं क्रियते तद्वयं न विध्यर्थः परं विध्यर्थस्तु किं भवति बलवदनिष्ठाननुबन्धित्वमात्रं। निषिद्धं यद्यद् भवति तस्य कर्माचरणेन किं भवति अस्माकं पापं भवति। तर्हि तत्र प्रायः यद्यद् निषिध्यते इदानीं असत्यं नानृतं वदेत् नासुरां पिबेत् नकलञ्जं भक्षयेत् इत्यादि निषेधवाक्यानि भवन्ति। तर्हि असुरापानं सुरापानं वा अनन्तरं किम् अनृतवदनं वा यदस्ति तत्र न शक्यते इति न शक्यते इत्यतः एव निषेधः। न शक्यते चेत् निषेधे कः प्राप्तपूर्वको हि निषेधः इति कश्चन नियमः अस्ति। तर्हि यत् रागादिना प्राप्यते तत्रैव निषेधः क्रियते। तर्हि तादृशस्थलेषु यद्यत् कृतिसाध्यम् इष्टसाधनं च भवितुम् अर्हति ते यदि निषेधविषयाः अभीप्सिताः अथवा उक्ताः तथा शास्त्रे तर्हि कथं क्रियते कृतिसाध्यत्वम् इष्टसाधनत्वं न विध्यर्थः परं बलवदनिष्ठ अनुबन्धित्वमात्रं विध्यर्थः। तर्हि किं नया किं बोध्यते तर्हि तस्य अभावः बलवदनिष्ठाननुबन्धित्वस्य अभावः नाम बलवदनिष्ठ अनुबन्धित्वमेव तेन ज्ञायते। किं भवति यत् निषिद्धस्य आचरणे पापं भवति पापेन च नरकं भवति तेन दुःखम् अनुभूयते इत्यतः नरकसाधनत्वमेव तत्र अभिप्रेतं शास्त्रेण तदेव च नया यदि बुध्यते तर्हि इदं सुलभं भवति। अतः तावदेव स्वीक्रियते इति एकं समाधानम्। अपरे किं वदन्ति इत्युक्तौ लाघवानुयायिनः वस्तुगत्या अर्थत्रयमुक्तं त्रिषु शक्तिरुक्ता विधेः इष्टसाधनत्वे कृतसाध्यत्वे बलवदनिष्ठ अनुबन्धित्वे पुनः निषेधस्थले पुनः एकमेव अर्थः इति परिकल्प्य
तस्याभावः उच्यते इत्यादिकं सर्वं किमर्थं लाघवात् किं क्रियते विशिष्टे शक्तिः नाम कृतिसाध्यत्व विशिष्ट इष्टसाधनत्व विशिष्ट बलवद अनिष्ट अनुबन्धित्वे एकत्रैव विधेः शक्तिः निषेधस्त्रे वा भवतु यत्र क्वापि वा भवतु एकत्रैव शक्तिः त्रिषु शक्तिरिति नास्ति तर्हि किं भवति विशिष्टम् एकं तस्य अभावः नया बोध्यते तर्हि किमस्ति विशिष्टाभावः यः अस्ति सः विशेषणाभावप्रयुक्तः कदाचित् कदाचित् विशेष्याभावप्रयुक्तः कदाचित् उभयाभावप्रयुक्तः इदं शिशाधेशाविशिष्टसिद्ध्यभावस्थैव तत्र यथा विशिष्टं तत्र भवति विशिष्टस्य अभावः तर्हि प्रकृते यत्र तु बलवदनिष्ठ अननुबन्धित्वं नास्ति तत्र किं भवति विशेष्याभावः तद् विशेष्यम् इति यदि स्वीक्रियते विशेष्याभावप्रयुक्त विशिष्टाभावरूप विशिष्टाभावः तत्र भक्षणे प्रसिद्ध्यति इत्यतः तत्र क्लेशः नास्ति अथवा बलवदनिष्टाननुबन्धित्व विशिष्टेष्टसाधनत्वे सति कृतिसाध्यत्व नाम तद्विशिष्टकृतिसाध्यत्वं विध्यर्थः तदभावश्च नया बोध्यमानः विशिष्टाभावः विशेष्यवती विशेषणाभावे विश्राम्यति तर्हि अत्र किं स्वीकृतं बलवदनिष्टाननुबन्धित्वं विशेषणम् इति स्वीकृतं विशेष्यवती नाम कृतिसाध्यत्व अथवा विशेष्यं किं कृतिसाध्यत्वम् इति विशेष्यं स्वीकृतं कृतिसाध्यत्वरूप विशेष्यवती कलञ्जभक्षणे विशेषणाभावप्रयुक्तः बलवदनिष्टाननुबन्धित्वरूप विशेषणाभावप्रयुक्तः विशिष्टाभावः विश्राम्यति तत्र अस्ति इत्यतः तत्र उपपाद्यते न कश्चित् क्लेशः इति इदानीं ह्येनेनाभिचरन् यजेते इत्यादौ कथं बलवदनिष्ठ अननुबन्धित्वम् अर्थः इदानीं ह्येनेनाभिचरन् यजेत इत्यत्र अभिचारः तत्र विधीयते तेन यः श्येनयागकर्ता यः भवति सः परम्परया तु नरकभाग् भवत्येव यतः श्येनेन किं क्रियते किंचित् अपूर्वं जायते तदुत्तरं तदपूर्ववशात् शत्रोः कथंचित् मरणं भवति इति अस्ति तर्हि कथंचित् वा भवतु अयं श्येनयागः नरकं प्रत्येव यतः अन्यस्य मरणं प्रति खलु इदं कारणं भवति तर्हि अस्य यागस्य कर्तुः तावत् नरकमेव भवति तर्हि श्येनयागः इति कश्चन आभिचारिकयागः श्येनयागः इत्येव तस्य नाम यथा श्येनः नाम किं ज्ञायते श्येनः ज्ञायते वा गरुडपक्षी श्येनः इत्युच्यते गरुडपक्षी यथा वा किं वेगेन आगत्य किं तत्र मत्स्यं गृह्णाति तद्वत् अयं यागः वेगेन शत्रुं हिनस्ति इति अस्ति तर्हि शत्रुमरणं शत्रुवधम् उद्दिश्य श्येनयागः क्रियते किन्तु इदं कथमस्ति इत्युक्तौ इदं विहितम् इदम् उपलभ्यते इदं साधारणतया अस्माकं कथं भवति स्वर्गकामः पशुकामः तत्कामः एतत्कामः कुत्रापि तस्य मरणकामः इति तथा नैव भवति किन्तु इदमेवम् अस्ति ज्ञायते तर्हि अनेन किं भवति अन्यस्य मरणं भवति चेत् तर्हि तत् पापकर्म एव तर्हि तेन तु श्येनयागकर्तुः नरकमेव भवति तर्हि अयं श्येनयागः बलवदनिष्ठ अननुबन्धी कथं भवति बलवदनिष्ठं यद् नरकं तस्य अनुबन्धी एव भवति तस्य कारणमेव इदं भवति तर्हि अत्र विध्यर्थस्तु कथं विधीयते निरूप्यते यतः अयं विधिः न तु निषेधः तर्हि अत्र तु वक्तव्यं किं श्येनयागे बलवदनिष्ठ अननुबन्धित्वरूपविध्यर्थः अस्ति इति वक्तव्यं तत् कथम् उपपाद्यताम् इति श्येनेनाभिचरन् यजेत इत्यादौ कथं बलवदनिष्ठ अननुबन्धित्वमर्थः श्येनस्य मरणानुकूलव्यापारस्य श्येनस्य नाम श्येनयागस्य मरणानुकूलव्यापारस्य हिंसात्वेन नरकसाधनत्वात् हिंसा अस्ति हिंसायास्तु निषेधः अस्ति मा हिंस्यात् सर्वा भूतानि इति हिंसायाः निषेधः तर्हि हिंसायाः निषेधः कृतश्चेत् निषिद्धकार्याचरणे किं भवति नरकं भवति तर्हि निषिद्धमिदं हिंसा निषिद्धा यागस्तु विहितः यागे तावत् विध्यर्थः वक्तव्यः हिंसावाक्येन तु किं ज्ञायते इदं तु बलवदनिष्ठ अनुबन्धी एव न तु अननुबन्धी इति तर्हि तत्र बलवदनिष्ठ अननुबन्धित्वरूप विध्यर्थः कथं वा भवति श्येनस्य मरणानुकूलव्यापारस्य हिंसात्वेन नरकसाधनत्वात् न च वैधत्वात् न निषेधः इति वाच्यम् वैधत्वात् नाम विहितत्वात् विधिसम्बद्धत्वात् श्येनयागस्य विधिविषयत्वात् अथवा अत्र निषेधः नास्ति अत्र माहिंस्यात् सर्वा भूतानि इति निषेधः
नैव युज्यते, इयं हिंसा एव न भवति, विहिते कथं हिंसात्वं, स एव वेदः इदमपि विधत्ते, अतः अत्र विहितत्वात्, वैधत्वात् नाम विहितत्वात् शेनयागस्य तस्य निषेध विषयत्वं न सम्भवति, अतः अस्य आचरणेन नरकं न भवति इति यदि आशंका क्रियते तर्हि उच्यते अभिचारे प्रायश्चित्तोपदेशात्। यद्यभिचारकर्म क्रियते तर्हि प्रायश्चित्तं विहितं तेनैव वेदेन पुनः। तर्हि कथमस्ति, शेनेनाभिचरण्यजेत इति आभिचारक्रिया अस्ति, अहिंसात् सर्वभूतानि इति हिंसानिषेधः अस्ति, पुनः इदं न भवति इति वक्तुं तु न शक्यते, यतः अयं दोषः। किमर्थं दोषः इति कथं ज्ञायते, नाम इदम् अनेन समीचीनं फलं लभ्यते इति नास्ति। किमर्थं, प्रायश्चित्तस्य विधानं। प्रायश्चित्तं कुत्र विधीयते, यत्र क्वापि दोषः अस्ति चेदेव प्रायश्चित्तं। सोमयागे कृते सति सोमयागाचरणेन प्रायश्चित्तं कर्तव्यं तु कुत्रापि नास्ति। दोषस्य अपनोदार्थमेव प्रायश्चित्तं, प्रायश्चित्तस्य लक्षणमेव तद्भवति, दोषस्य अपनोदार्थमेव। तर्हि अनेन दोषः अस्ति इति तु प्रायश्चित्तेन ज्ञायते अर्थापत्या। तर्हि प्रायश्चित्तेन इदं ज्ञायते, तर्हि अन्ततो गत्वा किम्, अत्र हिंसात्वम् अस्ति इत्येव निश्चीयते अनेन। तर्हि फलरूपवदनुष्ठाननुबन्धित्वं कथं वा शेनयागस्य सम्भवति इति आशंका। अभिचारे प्रायश्चित्तोपदेशात्। तर्हि इदानीं तत्र हिंसा नाम का इति विचार्यते, यतः इयं हिंसा इत्युक्तं खलु। हिंसा नाम का, साधारणतया मरणानुकूलव्यापारः हिंसा। तर्हि मरणानुकूलव्यापारः यदि हिंसा स्यात्, खड्गकारः कूपखननकर्ता सोऽपि दोषभाक्, तेनापि हिंसा एव कृता स्यात्। किमर्थं, खड्गकारः यः अस्ति, खड्गं यः करोति, खड्गमयं करोति, तत् खड्गं क्रीत्वा अन्यः कश्चित् अन्यं मारयति, तर्हि परम्परया खड्गकारः किं भवति, अन्यस्य मरणं प्रति कारणं भवति। तर्हि मरण अनुकूल अन्यमरण अनुकूलव्यापारः खड्गकर्तरि अस्ति, निर्मातरि अस्ति, न तु खड्गप्रयोक्तुः एव। खड्गप्रयोक्तुः इव खड्गकर्तरि अपि निर्मातुरपि किं भवति, इदानीं व्यापारवत्वम् अस्ति, अतः तेन हिंसा कृता स्यात्। तर्हि किं खड्गकनिर्माणं हिंसा इति अस्ति वा। अनन्तरं कूपखननं क्रियते केनचित्, तत्र कूपे कश्चित् पतित्वा म्रियते, तर्हि कूपखननकर्ता अपि इदव नास्ति। किन्तु किम्, एतद्विरुद्धं ज्ञायते, पापी कूपतटागानाम् इति कश्चन श्लोकः अस्ति। तर्हि कूपादिखननं, तेषां निर्माणं यदस्ति तत्सर्वं पुण्यकार्यमिति इदमस्ति, उक्तमस्ति। तर्हि इदं कथं युज्यते इति प्रश्नः। न च मरणानुकूलव्यापारमात्रं यदि हिंसा, तदा खड्गकारस्य कूपकर्तुश्च हिंसकत्वं स्यात्, हिंसकत्वापत्तिः। किमर्थं, गललग्न अन्नभक्षणजन्यमरणे अनन्तरं स्व आत्मवधत्वापत्तिश्च। इदानीं अन्नं सः खादति, गले लग्नं, तदुत्तरं तस्य प्रश्वासादिकं न जातम्, अतः तेन सः मृतः। इदं वस्तुगत्या अस्माकं तथा न प्रसिद्धं, किन्तु यः मत्स्यादिकं यैः भुज्यते तेषाम् उच्यते यत् तत् मत्स्यस्य यत् मेरुदण्डः भवति खलु, स्पैन् अथवा रिब्स्, तदन्तः गत्वा लग्नं भवति, तेन जनानां मरणमपि भवति कदाचित्। तर्हि तत्र आत्महत्यापत्तिः, आत्महत्या तु दोषः। तर्हि किं जातं, तर्हि तत्र हिंसात्वम् आगतं। गललग्न अन्नभक्षणजन्यमरणे स्व आत्मवधत्वापत्तिश्च इति वाच्यम्। इति चेत् तथा न, हिंसा नाम न केवलं मरणानुकूलव्यापारः, परं मरणोद्देश्यकत्वस्यापि विशेषणत्वात्, मरणोद्देश्येन मरणानुकूलव्यापारः। अस्य मरणं भवतु इति संकल्प्य यदा मार्यते तदानीमेव मरणम्। इदं पर्फेक्ट् किम्, इदानीमपि मर्डर् नाम किम् एकं भवति, इदानीं तत्र व्यत्यासः अस्ति, कल्पबुल् होमिसैड् एवं मर्डर् इति द्वयं भवति। IPC मध्ये अपि तत्र सेक्शन् द्वयं भवति, 229, 300 इति। मर्डर् क्रियते चेत् तस्य मरणदण्डः,
कल्पबल होमिसैड चेत् तस्य मरणदण्डः न भवति किन्तु कथं निश्चीयते सेक्शन पश्यामश्चेत् वस्तुतः इदं मया निरूपितं वस्तुतः तत्र तत्र सेक्शन मध्ये यत्तैः लिखितमस्ति तत्र व्यत्यासः नास्ति नाम तत्र तेषां लक्षणकरणे दोषः अतः अनन्तरं बहु तैः क्लेशाः अनुभूयन्ते अतः किं क्रियते जड्ज्मेण्ट् इत्यादिकं तैः रेफर् क्रियते तत्र किं भवति इत्युक्तौ यत्र इंटेन्शन संकल्पः यदि अस्ति मरणं अस्य तदुद्देश्येन मरणानुकूलः यदि संकल्पः तेन कृतः इति इंटेन्शन ऑफ किलिंग एनीवन इफ दैट कैन बी सब्स्टेंशिएटेड यदि तद् निरूपयितुं शक्यते तर्हि तद् मर्डर यदि तथा निरूपयितुं न शक्यते चेत् तद् मर्डर न नाम कदाचित् एवं स्यात् कथञ्चित् एक्सिडेंटली एवं स्यात् कदाचित् तर्हि तादृशस्थलेषु अनन्तरम् इतोपि अग्रे गत्वा कदाचित् सेल्फ डिफेन्स मध्ये स्यात् औट ऑफ सेल्फ डिफेन्स कदाचित् एवं स्यात् तर्हि तादृशस्थलेषु तर्हि तद्वदेव इदमस्ति इदानीं मरणोद्देश्येन मरणानुकूलव्यापारः इत्यवश्यं वक्तव्यं तत्र मरणोद्देश्य नाम अस्य मरणं भवेत् इदानीं खड्गकर्तुः तथा भवति वा अस्य मरणं भवेत् इति कृत्वा सः खड्गं न निर्माति तस्य जीविका अस्ति खड्गनिर्माणेन सः स्वजीविकां सः अर्जयति एवं कूपकर्तुः अपि अत्र अस्मिन् कूपे यत् जलमस्ति तेन मम कार्यं सिद्ध्येत् अथवा सर्वेषां कार्यं सिद्ध्येत् इति कृत्वा सः कूपखननं करोति तत्र गत्वा कश्चित् पतति चेत् अनेन कथं दोषः कृतस्य नैव स्यात् तर्हि इदानीम् अतः किं क्रियते अतः मरणोद्देश्यस्य उद्देश्यकत्वस्यापि विशेषणत्वात् इदानीम् अन्योद्देश क्षिप्त नाराचहत ब्राह्मणस्य तु वाचनिकं प्रायश्चित्तम् इदानीं किमस्ति अतः अत्र सर्वत्रापि हिंसात्वं नास्ति इदानीं कश्चित् आशंका पुनः ब्राह्मणहत्या यदस्ति सः तत्र अत्यन्तं दोषः अस्ति इति शास्त्रेषु ज्ञायते वस्तुतः तेन बाणः क्षिप्तः वस्तुतः अन्यं कञ्चन मारयितुम् उद्दिष्टम् अन्योद्देश्येन अथवा किमपि पक्षिणं वा किमपि उद्दिश्य सः इदं कृतवान् मध्ये ब्राह्मणः आगतः सः मृतः तर्हि इदानीं किं यदि ब्राह्मणहत्या इति कदा भवति ब्राह्मणोद्देश्येन ब्राह्मणानां मरणानुकूलव्यापारः क्रियते चेत् तद् ब्राह्मणहत्या तदानीं ब्रह्महत्यादिदोषावृत्तिः तर्हि तत्र किं क्रियते अतः एव तत्र वाचनिकं प्रायश्चित्तं तत्र किमपि प्रायश्चित्तम् उक्तं न तु ब्रह्महत्यादोषभाक् सः भवति इत्युक्तं होमिसैड् वत् अत एव अतः हिंसा एवमस्ति इति कृत्वा अत्र क्लेशः नास्ति अतः शेनेपि तथा नास्ति इति चेत् तर्हि अन्ततो गत्वा किम् आगतं शेने नास्ति इति न शेनेपि आगतं किमर्थं शेनयागः किमर्थं क्रियते नाम शत्रुमरणमुद्दिश्य एव क्रियते अस्य मरणं भवतु इति विनिश्चित्य अत्र अभिचारः क्रियते कदापि अभिचारः नाम क्षुद्रपूजा इति इदानीम् उच्यते ब्लैक मैजिक काली जादू अथवा किमुच्यते अन्यत् सर्वं हिन्द्यां तान्त्रिक इति न सम्यक् अस्माकं प्रदेशे तु क्षुद्रपूजा इति उच्यते क्षुद्रं नाम अल्पम् इति नाम कस्यचित् मरणं भवतु कस्यचित् क्लेशः भवतु इति कृत्वा तत्र आभिचारादिकक्रियाः क्रियन्ते तर्हि अत्र तु कथमागतं तर्हि अन्तितो गत्वा पूर्वपक्षिणाम् अभिप्रायः कः इत्युक्तौ तर्हि शेनयागोऽपि हिंसा मा हिंस्यात् इति निषेधः अस्ति अन्तितो गत्वा किम् उपस्थापितं वैधत्वात् हिंसात्वं नास्ति इति वक्तुं न शक्यते प्रायश्चित्तः अस्ति एवमेव हिंसावत्वमपि तत्र अवश्यम् आगच्छति यतः मरणोद्देश्येन मरणानुकूलव्यापारः एव सः अतः तत् सः हिंसात्वात् निषिद्धत्वात् तस्य आचरणे बलवदनिष्ठ अनुबन्धी एव भवति सः तत् न तु अननुबन्धी इत्यतः विद्युत्तस्य तत्र कथम् अन्वयः क्रियते इत्याशङ्कायाम् उच्यते श्येनवारणाय अदृष्ट अद्वारकत्वेन विशेषणात् तर्हि किं क्रियते हिंसायाः लक्षणं परिवर्त्यते हिंसा नाम किम् इत्युक्तौ न केवलं मरणोद्देश्येन मरणानुकूलव्यापारः अपि तु अदृष्टम् अद्वारीकृत्य यः मरणोद्देश्येन मरणानुकूलव्यापारः अस्ति सः व्यापारः हिंसा नाम किमस्ति इदानीं तस्य मरणं भवतु इति संकल्प्य साक्षात् खड्गेन शिरश्छेदनं कृतं तत्र अदृष्टं किमपि नास्ति
नाम अपूर्वं पुण्यं वा पापं वा किमपि पापवत्तता किमपि अदृष्टं किमपि न उत्पद्यते साक्षात् गत्वा तत्र मरणं कृतं तत्र मारितवान् इति कृत्वा सः मृतः इयं हिंसा किन्तु शेनयागः कथं कार्यं करोति अयं शेनयागः करोति चेत् सः कथं अयं गत्वा शेनयागं यः करोति सः गत्वा तं न मारयति तत् अनेन शेनयागः क्रियते चेत् किञ्चित् अदृष्टं जायते तददृष्टं कीदृशम् अन्यमरणानुकूलम् अदृष्टमिदं तस्य मरणार्थं यादृशं परिकल्पितं भवेत् तादृशं भवति तादृश काचित् स्थितिरागच्छति पुस्तकते एकं सीरीस् आफ् मूवीस् अस्ति एकम् इदमेव ते कथञ्चित् तेषां मरणं भवति अरे न स्मरामि इदानीं तत् कथं भवति इत्युक्तौ कस्मिंश्चित् एकस्मिन् सन्दर्भे सर्वेषां मरणं भवेत् एर्प्लेन् मध्ये वा कुत्रचित् सः कश्चित् तस्य कथञ्चित् सः जानाति नाम सिक्स्त् सेन्स् इव एते सर्वेषामपि मरणं भवति इति कृत्वा सः किं करोति इत्युक्तौ सर्वानपि तत्र अवरोधं कृत्वा तत् कार्यं यथा न भवेत् तथा अयं करोति किन्तु अनन्तरं पश्यति चेत् एकैकः कथञ्चिदपि वा तस्य मरणम् अवश्यं भवति स्क्रीम्स् इति वा किमपि अस्ति इति मन्ये न स्मरामि तत् मूवी 5 or 6 पार्ट्स् आगतमस्ति तत् तत्र सर्वत्रापि इदमेव भवति सर्वम् आदौ 15 मिनिट्स् कथं तेषां मरणं स्यात् इति दर्शयति तत् सर्वं तस्य स्वप्नवद्वा सिक्स्त् सेन्स् मध्ये आगच्छति सः सर्वमपि तत्र इदं करोति अवरोधं करोति तदुत्तरम् एकैकस्य तत्र ये आसन् तेषां सर्वेषां मरणं कथम् अभवत् इत्येव तस्य किं फिल्म् इत्यस्य विषयः भवति तर्हि नाम तस्य मरणं यथा भवेत् तथा तत्र कल्पितं भवति तादृश इदम् आगच्छति तर्हि किं भवति शेनयागाचरणेन किञ्चित् अदृष्टं जायते तद्द्वारा एव तस्य मरणं भवति तर्हि किं जातम् इदम् अदृष्टं द्वारीकृत्यैव अयं यागः यः अस्ति सः मरणोद्देश्येन मरणानुकूलव्यापारः न तु अदृष्टम् अद्वारीकृत्य अदृष्टाद्वारकत्वेन इति तदेव अत एव अनन्तरं काशीमरणात् मुक्तिः इति किञ्चित् अस्ति किमस्ति काशीमरणान् मुक्तिः काश्याम् यदि मरणं भवति चेत् साक्षात् मुक्तिरेव अतः बहवः तत्र गत्वा वसन्ति इदानीम् अत एव काश्यां तत्र गृहाणां क्रयणं कथं भवति इत्युक्तौ मरणपर्यन्तं तत्र धर्मशालासु भवता 1 BHK स्वीकर्तुं शक्नोति तदर्थं बहु अधिकं न 10 लक्षकं वा 15 लक्षकं वा तस्य इदं भवति कियत्पर्यन्तं तस्य स्वामित्वं तव इत्युक्तौ तव मरणपर्यन्तं तव मरणोत्तरम् अन्यः कश्चित् तत् स्वीकृत्य इट्स् नाट् लैफ् टैम् दिस् थिङ्ग् बट् यु केन् स्टे अंटिल् यू डै इति किमर्थमिति चेत् तत्र बहवः गत्वा तत्र वसन्ति मम मरणं भवतु काश्याम् अनन्तरं कदाचित् एव तत्र मरणार्थं तत्र गच्छन्ति कदाचित् दिनद्वयं किमपि गृहे कार्यमस्ति अथवा किमपि गृहे फङ्क्षन् अस्ति इति आगत्य नाम तत्र मरणार्थमपि शिवस्य अनुग्रहः अपेक्षते अतः इदानीम् इदम् उच्यते तदेव अत एव काशीमरणार्थं कृतशिवपूजादेरपि न हिंसात्वं केनचित् शिवपूजा क्रियते कः सङ्कल्पः मम काशीमरणं भवतु इति सङ्कल्पः अयं मरणोद्देश्येन मरणानुकूलव्यापारः स्वात्मनः मरणोद्देश्येन मरणानुकूलव्यापारः तर्हि किं शिवपूजनं हिंसा वा नास्ति तर्हि कथम् इति चेत् अत्र अदृष्टद्वारा एव सः व्यापारः मरणं प्रति कारणं भवति किमर्थम् अनेन शिवपूजनं तत्सङ्कल्पेन क्रियते मम काशीमरणं भवतु इति तदनुकूलम् अस्य किञ्चित् अदृष्टं भवति तेन सः काशीं गच्छति तत्र गत्वा म्रियते चेत् इदानीं किं जातम् अदृष्ट अद्वारकत्वेन मरणोद्देश्येन मरणानुकूलव्यापारः तत्र शिवपूजनम् इति कृत्वा तस्य हिंसात्वं वार्यते अतः प्रकृते शेनयागस्यापि हिंसात्वं नास्ति अत एव काशीमरणार्थं कृतशिवपूजादेरपि न हिंसात्वं न च साक्षान्मरणजनकस्यैव हि हिंसात्वं शेनस्तु न तथा किन्तु तज्जन्य अपूर्वम् इति वाच्यम् तर्हि अत्र उच्यते इति चेत् तत्र उच्यते खड्गघातेन ब्राह्मणे व्रणपाकपरम्परया मृते हिंसा अथवा अनापत्तेः यदि एवं रीत्या त्वया उच्यते
साक्षात् न भवति अदृष्टद्वारा भवति इति तर्हि खड्गघातेन ब्राह्मणेन खड्गघातः कृतः तेन साक्षात् सन् मृतः व्रणं जातं व्रणस्य पाकवशात् तत् सेप्टिक् जातं तदुत्तरं तस्य मरणं जातं तर्हि किमस्ति साक्षान् न च मरण तथा च किं अतः किमुच्यते तर्हि खड्गघातेन तर्हि किं जातम् अदृष्टद्वारा एव तस्य मरणं जातं न तु खड्गघातेन इति कृत्वा यः आदौ खड्गघातं कृतवान् तस्य हिंसात्वं न स्यात् एवं रीत्या शेनयागस्य हिंसात्ववारणाय यदि एवं रीत्या परिष्कारः क्रियते तर्हि अन्यत्र यत्र इदानीं खड्गघातः कृतः अनन्तरं तद्व्रणस्य पाकवशात् कदाचित् अनन्तरं तेन मृतं चेत् अस्य हिंसात्वं न स्यात् हाँ तदेव उच्यते अन्ततो गत्वा किं यत्नः कः इत्युक्तौ हिंसात्वं वारयितुं किन्तु अन्यत्र यत्र हिंसात्वम् अपेक्षते तत्र हिंसात्वं न स्यात् तेन इति वाच्यम् इति चेत् केचित् तु शेनस्य हिंसा फलं न तु मरणं तेन किं ते केचन किं वदन्ति शेनयागस्य फलं मरणं चेत् खलु अयं क्लेशः शेनस्य फलं किं हिंसा एव फलं नाम शेनयागेन किं भवति मरणानुकूलव्यापारो भवति न तु मरणं मरणोद्देश्येन मरणानुकूलव्यापारः शेनयागस्य फलं न तु मरणं तस्य मरणं भवति न वा इति तदन्यत् तद् शेनयागाधीनं न तत् तस्य इदमधीनं तस्य उपरि उपघातः यथा भवेत् तथा भवेत् न टेक्निकली मरणं न जातं मरणान् सर्वदा मरणोद्देश्येन मरणानुकूलव्यापारः मरणं जनयति इति न एवं खलु असैसिनेशन्स् मध्ये इदानीं ट्रम्प् अस्ति ट्रम्प् उपरि शूटिंग् जातं तर्हि मरणोद्देश्येन मरणानुकूलव्यापारः जातः किन्तु तस्य मरणम् अभवत् वा सर्वदा मरणानुकूलव्यापारेण मरणं भवति इत्येव न इति न नियमः तर्हि किं जातं टेक्निकली यु आर् नाट् डूयिङ्ग् हिंसा नाम न भवेत् न भवेत् इति न उच्यते इदानीं तस्य मरणार्थं कश्चन व्यापारः भवेत् अदृष्टद्वारा अयं न कुर्यात् यदि एवं यथा यत्र उक्तं तदा तत् मरणानुकूलव्यापारः जातः तर्हि सः किं मरणानुकूलव्यापारः व्यापारकर्ता तो अयं नास्ति शेनयागकर्ता मरणानुकूलव्यापारकर्ता न शेनयागात् उत्पन्नः कश्चित् किञ्चित् अपूर्वं मरणानुकूलव्यापारं प्रति कारणं भवति तर्हि तादृश अपूर्वात् अथवा तादृशव्यापारः कश्चित् तस्य अदृष्टवशात् सः यथा इदानीं असैसिनेशन् ट्रायल् जातं तथा इदं भवति वा त्रायते वा तत्तु भवति न भवान् परिहारं पृच्छति यदि अनेन शेनयागः कृतः तस्य फलं यथा न स्यात् तथा अन्ये कुर्वन्ति वा इति अन्ये कुर्वन्ति अथवा तस्य अदृष्टं भवत्येव किं बलवत् किम् अदृष्टं बलवत् शेनयागेन यदृष्टं जातं तद्बलवद्वा तस्य जीवनयोनि कारणं यत् अदृष्टं तद्बलवद्वा यद्बलवत् तदेव फलति तदेव खलु उच्यते बलवद् विघ्न विनाशः इत्यादिकं विघ्नस्थले अपि किं नियमयति अनेन क्रियते न क्रियते कियद् किं मङ्गलं कर्तव्यम् इत्युक्तौ तत्र किमपि नियामकं किमपि नास्ति यदि समाप्तं तर्हि मङ्गलं पर्याप्तं यदि न समाप्तं तर्हि मङ्गलं न पर्याप्तं विघ्नानामेव बलवत्वं निश्चीयते फलबलकल्प्यं तत्सर्वम् किन्तु प्रकृते किमस्ति शेनयागस्य फलं न मरणं परन्तु हिंसाफलं तेन किं शेनयागकर्तुः हिंसाकरणत्वं नागतं तावदेव तेन वारितं मा हिंसात् सर्वभूतानि इत्यतः बहिरागतम् अस्माभिः इति अतः एव केचित् इदं सम्यक् नास्ति यतः तेनापि वा तस्य मरणं भवति चेदपि परम्परया तस्य कारणं तु इदमपि भवति खलु इति अस्ति एव अतः एव केचित् तु शेनस्य हिंसाफलं न तु मरणं तेन शेनजन्य खड्गघातादिरूपा हिंसा अभिचारपदार्थः इदानीं पश्यतु तस्य फलं किं
खड्गघातः तस्य फलं न तु मरणं तस्य च पापजनकत्वम् अतः श्येनस्य वैधत्वात् पाप अजनकत्वेपि अग्रिमपापं प्रतिसन्धाय सन्तः न प्रवर्तन्ते इत्याहुः। अतः किं कुर्वन्ति सन्तः न प्रवर्तन्ते नाम इदं किमस्ति इदं पापं न जनयति साक्षात् परं पापजनकं कर्म प्रति इदं कारणं भवति नाम खड्गघातः अस्य फलं खड्गघातं परं पापजनकं तर्हि परम्परया इदमपि पापजनकम् इति कृत्वा अयं तु दोषभागे एव भवति इति कृत्वा सन्तः इदं सर्वम् अभिसन्धाय न प्रवर्तन्ते। ये सात्विकाः जनाः ते इदं सर्वमपि विचार्यैव श्येनयागाचरणं न कुर्वन्ति। आचार्यास्तु आप्ताभिप्रायो विध्यर्थः नाम आप्ताभिप्रायः एव विध्यर्थः न तु इदं सर्वम् इति तेषाम् अभिप्रायः। उदयनाचार्याः प्रायः आचार्याः नाम ते भवन्ति। पाकं कुर्युः इत्यादौ आज्ञादिरूप इच्छावाचित्ववत् लिङ् मात्रस्य इच्छावाचित्वं लाघवात्। पाकं कुर्याः कुर्याः कुर्यास्तां कुर्यासु कुर्याः कुर्यास्तं कुर्या नाम मध्यमो पुरुषे इत्यादौ आज्ञादिरूप इच्छावाचित्ववत् लिङ् मात्रस्य इच्छावाचित्वं लाघवात्। तर्हि इच्छा एव तत्र विध्यर्थः। एवञ्च स्वर्गकामो यजेत इत्यादौ यागः स्वर्गकाम कृति साध्यतया आप्तेष्टः। अत्र पश्यतु इदानीम् इदं सर्वम् आप्तेष्टत्वं परिज्ञाय अस्माभिः कार्यं क्रियते। किमर्थं केनचित् उक्तं पाकं कुर्याः गुरुणा उक्तं सर्वैः क्रियते चेत् न सर्वैः उच्यते चेत् न क्रियते अस्माभिरपि कार्यं येन उच्यते चेत् क्रियते तेन उच्यते चेत् अस्माभिः क्रियते। तर्हि कः सः आप्तः। तर्हि तदपि इदानीं पाकं करोतु इति गुरुणा गुरुः यदि किम् आज्ञां ददाति तर्हि किमर्थं तस्य इच्छा तत्र नास्ति वस्तुगत्य पाककरणे गुरुभिरुक्तमिति कृत्वा अयं करोति। तर्हि किं तत्र सः इच्छां साधयति तत्र कारणं किं गुरु आज्ञा। तर्हि आप्तेष्टः किम् आप्तेष्टं तत् अतः अहं तत् करोमि। वेदः आप्तः आप्तोक्तः ईश्वरोक्तः आप्तोक्तत्वात् वेदेन उक्तमित्यतः अहं करोमि इति इच्छा मात्रं तत्र विध्यर्थः। इच्छा कस्य इच्छा आप्तेच्छा आप्तेच्छा विषये प्रवृत्तिः अस्माकं यत्र क्वापि वा भवतु। एवञ्च स्वर्गकामो यजेत इत्यादौ यागः स्वर्गकाम कृतिसाध्यतया आप्तेष्टः इत्यर्थः। ततश्च आप्तेष्टत्वेन इष्टसाधनत्वादिकम् अनुमाय प्रवर्तन्ते। तर्हि अनुमानम् इदम् आप्तेष्टमिति कृत्वा ममेष्टसाधनं कृतिसाध्यं बलवदनिष्ठानानुबन्धित्वम् इति इदं त्रयम् अनुमीयते। अनन्तरं विधिना न ज्ञायते। विधिना आप्तेष्टत्वं ज्ञायते। आप्तेष्टत्व इदं किं कथं भवति यागः मत्कृतिसाध्य मदिष्टसाधन मद बलवद् अनुबन्धी बलवद् अनिष्ट अनुबन्धी आप्तेष्टत्वात् इत्यनुमीयते। कलञ्जभक्षणे तद्भावान् न प्रवर्तते जातम्। यागः मदिष्टसाधन मत्कृतिसाध्यं यागः मदिष्टसाधन किं मदिष्टसाधनं मत्कृतिसाध्यं मद्बलवद् अनिष्ट अनुबन्धी आप्तेष्टत्वात् इति तत्र इदं सर्वम् अनुमाय अनुत्तरं प्रवृत्तिः। नाम साक्षात् इदं त्रयं ज्ञात्वा न प्रवर्तते। साक्षात् आप्तेष्टत्वं ज्ञायते शब्देन तदुत्तरम् आप्तेष्टत्व हेतुना तत्र इदं त्रयम् अनुमीयते तदुत्तरं प्रवर्तते इति तत्र अभिप्रायः भवतु। अत्रैव स्थापयामः। तावदेव किञ्चित् अधिकं जातम्।